प्रार्थनाम् उक्त्वा वयं वर्गस्य आरम्भं कुर्मः। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम् संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम्। शुभ सायंकालः। अस्माकं समासवर्गे सर्वेषां स्वागतम्। परीक्षादृष्ट्या अपि च कार्यकर्तॄणां ज्ञानार्थमपि वयम् अद्य समासवर्गम् आयोजितवन्तः। अत्र कोविदं पठन्तः छात्राः, पुनः गीताप्रवेशं पठन्तः छात्राः, अन्ये कार्यकर्तारः सर्वे भागं स्वीकर्तुं शक्नुवन्ति। अस्य वर्गस्य चालकः अस्ति अस्माकं श्रीरामः महोदयः। महोदयः दक्षिणक्षेत्रस्य संघटनमन्त्री अस्ति। महोदयः अस्मासु सुपरिचितः अस्ति भगवद्गीतां वर्गेषु प्रवचनवर्गेषु। यद्यपि महोदयः गीतामृतवर्गान् चालयति, महोदयस्य पठनादिकं व्याकरणे आसीत्। अद्य वयं महोदयस्य व्याकरणपाठनस्यापि आस्वादनं कुर्मः। अस्मिन् वर्गे वयं सर्वे उपस्थिताः इति निश्चयेन भाग्यवन्तः। अग्रे वर्गं नेतुं महोदयं प्रार्थये। सर्वेषां नमस्कारः। समासविषये वयं किञ्चित् अध्ययनं कुर्मः इति अस्माकं कार्यकर्तॄणां निवेदनम् आसीत्। बहुकालादेव चिन्तनं प्रचलति समासविषये अध्येतव्यम् इति, किन्तु भिन्नभिन्नकारणैः अग्रे अग्रे गच्छति स्म। तदा इदानीम् आरब्धम्। परीक्षादृष्ट्या इति भगिनी उक्तवती, परीक्षादृष्ट्यापि भवति, तथा किञ्चित् न जानामि कथं संक्षेपेण एतद् भवितुम् अर्हति इति। कश्चन विस्तरः अपि आवश्यकः भवति अत्र एतस्य पृष्ठतः। तथा समासविषये झटिति एक कैप्सूल् मध्ये दानम् इति किञ्चित् कठिनं कार्यमेव भवति। प्रयत्नं कुर्मः। अद्य एक उपोद्घातः भवति। समासविषये सामान्यतया वयं सर्वे परिचिताः, कारणं कोविदवर्गे स एव प्रधानविषयः। समासमेव वयं सर्वे पठन्तः स्मः। समासप्रकरणस्य उपोद्घातद्वारा वर्गस्य प्रारम्भं कुर्मः। सामान्यतया समासविषये ज्ञातव्याः ये अंशाः सन्ति तेषां विषये वयं पश्यामः। तद्दृष्ट्वा अनन्तरं सूत्राणामपि कश्चन परिचयः अस्माकम् आवश्यकः। यतः समासपठनाय किञ्चित् प्रमाणेन सूत्रपठनमपि अपेक्षितं भवति। कदाचित् येषां सूत्रविषये परिचयः न स्यात्, तथापि तेपि श्रोतुं शक्नुवन्ति, कथं प्रचलति इति किञ्चित् अवगमनं भवति। अतः शृणुमः, अवगच्छामः क्रमेण। यतः समासनिर्णयविषये समासविधायकशास्त्रं यदस्ति तस्य ज्ञानं बहु मुख्यम्। इत्युक्ते विधायकशास्त्रं नाम पाणिनेः सूत्रम्। अतः तस्य विषये ज्ञानं किञ्चित् अपेक्षितमेव भवति। क्रमेण वयं पश्यामः। अवगमनं न भवति इति न, किञ्चित् पृष्ठतः सावकाशं शृणुमः चेत् अवगमनं भवत्येव। अतः
समासः पदविधिः अस्ति, पदसम्बन्धी विधिः पदविधिः, तद्धितः अपि एवमेव पदविधिः इति उच्यते। अतः आरम्भे अस्माभिः ज्ञातव्यः कश्चन शब्दः अस्ति वृत्तिः इति। तद् आरम्भं कुर्मः भगिनि। स्लैड्। वृत्तिः इति एकः शब्दः अस्माभिः ज्ञातव्यः अस्ति। वृत्तिः नाम का? बहुषु शास्त्रेषु वृत्तिशब्दस्य भिन्नभिन्नाः अर्थाः सन्ति। व्याकरणशास्त्रे वृत्तिः इति शब्दस्य सामान्यतया लोके वृत्तिः इत्युक्ते प्रवृत्तिः अथवा उद्योगः, प्रयत्नः, अथवा वेदान्तशास्त्रे वृत्तिः इत्युक्ते चित्तवृत्तिः इति वदन्ति। व्याकरणशास्त्रे वृत्तिः नाम का इत्युक्ते अत्र तत्र अर्थः अपि लिखितः अस्ति। अहम् अर्थमपि विवरणमपि करोमि। समुदायशक्त्या विशिष्ट एकार्थ प्रतिपादिका वृत्तिः। समुदायशक्त्या विशिष्ट एकार्थ प्रतिपादिका वृत्तिः। विग्रहवाक्य अवयव पदार्थेभ्यः परः अन्यः योऽयं विशिष्ट एकार्थः तत्प्रतिपादिका वृत्तिः। इदानीं समासः अस्ति। समासे पदानि सन्ति, शब्दाः सन्ति, तेषां शब्दानाम् अर्थाश्च सन्ति। परन्तु यदा ते शब्दाः समासरूपेण एकत्र आगच्छन्ति तदा तेषां काचित् समुदायशक्तिः भवति। समुदायस्य काचित् शक्तिः भवति। समुदायशक्त्या, समाजशक्त्या तच्छब्द भिन्नः अन्यः कश्चन विशिष्टः एकार्थः प्रतिपादितः भवति। वयं पश्यामः, केवलम् एतदेक वाक्यमेव, तस्य किञ्चित् विवरणं करोमि। एवम् अर्थस्य ईदृशस्य अर्थस्य प्रतिपादनं या करोति सा वृत्तिः। वृत्तिः सा अस्ति या तेषां घटकानां योजनं करोति। यथा इदानीं पुष्पमाला अस्ति इति चिन्तयतां। पुष्पमाला अस्ति, तत्र तन्तुः अस्ति। पुष्पाणि पृथक् पृथक् विद्यमानानि यथा तन्तुः योजयति तथा वृत्तिः अपि योजनं करोति। सर्वाणि घटकानि एकत्र गृहीत्वा माला इति रूपं ददाति। अतः पुष्पेभ्यः भिन्ना एव भवति माला। यद्यपि पुष्पाणि एव तत्र सन्ति तथापि वयं माला इति वदामः। कारणं संयोजनकारणेन मालात्वम् आगच्छति तत्र। एवमेव एतदेव कार्यं करोति वृत्तिः। विग्रहवाक्य अवयव पदार्थेभ्यः परः यः अयं विशिष्ट एकार्थ प्रतिपादिका तत्प्रतिपादिका वृत्तिः। एतस्य अर्थं वयं किञ्चित् अग्रे पश्यामः। अग्रिमं गच्छामः। एषा च वृत्तिः अस्ति पञ्चधा भवति। पञ्चवृत्तयः सन्ति। सामान्यतया वयं पठितवन्तः स्यामः। इदानीं यद्यत् वदामि तत्सर्वम् अस्माकं समासपुस्तके विद्यमानानि कार्याणि एव। समासः इति एकं पुस्तकमस्ति, वयं सर्वे दृष्टवन्तः स्यामः। अत्यन्तम् उत्तमं पुस्तकम्, एकम् उत्तमं मार्गदर्शकं पुस्तकं। तत्रत्यानि कार्याणि एव वयम् इदानीम् अधिकतया चिन्तयामः अद्यतनवर्गे। कथं समासपुस्तकं पठनीयम् इत्यपि एकः विषयः अस्ति। तदैव समासपुस्तकं गृहीत्वा अर्थज्ञानम् इत्यपेक्षया अतएव किञ्चित् तस्य विवरणं क्रियते। अत्र
अत्र पञ्च वृत्तयः सन्ति। कृद्वृत्तिः, तद्धितवृत्तिः, समासवृत्तिः, एकशेषवृत्तिः, सनाद्यन्तधातुवृत्तिः इति वृत्तयः पञ्च सन्ति। कृद्वृत्तिः सर्वेषां कृदन्तानाम् एकत्र अंतर्भावः यत्र भवति सा कृद्वृत्तिः। कृत् प्रत्ययाः इति केचन प्रत्ययाः सन्ति। सर्वदा कृत् प्रत्ययाः धातुभ्यः परं विहिताः भवन्ति। ये प्रत्ययाः धातुभ्यः परं विधीयन्ते ते कृत् प्रत्ययाः। इदानीम् उदाहरणं पच् इति धातुः। तत्र एकस्य कृत् प्रत्ययस्य योजनेन पाचकः इति रूपं भवति। पचति इति पाचकः। एषः एकः कृदन्तः शब्दः। इदानीम् अत्र पाचक इति शब्देन पाकव्यापारः, पाकः इति काचित् क्रिया, अनन्तरं तस्य कर्ता इति एतद्द्वयमपि ज्ञातं भवति। कृद्वृत्तिः एतम् अंशद्वयमपि बोधयति, एतदंशद्वयमपि बोधयति। अग्रिममस्ति तद्धितवृत्तिः। दाशरथिः, दशरथस्य अपत्यं पुमान् इति तस्य विग्रहवाक्यम्। वयं सर्वदा चिन्तयामः विग्रहवाक्यं समासे एव भवति इति, तथा नास्ति। सर्ववृत्तीनामपि विग्रहवाक्यं भवति। पचति इति पाचकः, तदपि एकं विग्रहवाक्यं। दशरथस्य अपत्यं पुमान् दाशरथिः, तदपि एकं विग्रहवाक्यमेव। तत्रापि कश्चन तद्धितप्रत्ययः दशरथशब्दात् परं योजितः, अतः दाशरथिः इति रूपम् अस्ति। अग्रिममस्ति अस्माकं विषयः समासवृत्तिः। राज्ञः, पुरुषः, राजपुरुषः। राज्ञः इति भिन्नं पदं, पुरुषः इति भिन्नं पदं, राजपुरुषः इति योजनेन एकार्थी भावः भवति। एतदेव वृत्तिः करोति। समासः राजपुरुषः इति पदं किं करोति? राज्ञः इति भिन्नं पदं, पुरुष इति भिन्नं पदम् अनयोः योजनं कृत्वा एकं विशिष्टम् अर्थं प्रतिपादयति। अग्रिममस्ति एकशेषवृत्तिः। एकशेषः वस्तुतः तद्विषये किञ्चित् वयम् अग्रेपि पश्यामः। एकशेषविषये एकशेषः बहूनां मनसि चिन्तनम् एकशेषः समासः इति। एकशेषः समासः न, माता च पिता च पितरौ। अत्र एकः शिष्यते। विग्रहवाक्ये पदद्वयं माता पिता इति, किन्तु यदा वयं एकशेषवृत्तिं कुर्मः तदा पितरौ इति ततः एक एव शब्दः शिष्यते, एकशेषः। एवं बहूनि उदाहरणानि सन्ति। अहं केवलम् एकम् उदाहरणम् उक्तवान्। इदानीं भ्राता च स्वसा च भ्रातरौ इति उदाहरणम्। एवं बहूनि उदाहरणानि सन्ति, अग्रे वयं द्रक्ष्यामः। एषापि एका वृत्तिः, एकशेषवृत्तिः। अग्रिममस्ति सनाद्यन्तधातुवृत्तिः। पठितुम् इच्छति, पिपठिष्यति। सन् इति प्रत्ययः। एवं 12 प्रत्ययाः सन्, क्यच्, काम्यच्, एवं बहवः प्रत्ययाः सन्ति। एते सर्वे सम्मिलिताः सनाद्यन्तधातुवृत्तिं कुर्वन्ति। अतः एते पञ्चविषयाः ज्ञातव्याः। कृद्वृत्तिः, तद्धितवृत्तिः, समासवृत्तिः, एकशेषवृत्तिः, सनाद्यन्तधातुवृत्तिः इति। तत्र अस्माकं सम्बद्धविषयः समासवृत्तिः इति अयं विषयः। अस्य विषये वयं पठिष्यामः अग्रे। अग्रिमम् एकं पदं वयं सर्वदा शृणुमः, विग्रहः अथवा विग्रहवाक्यं। को नाम विग्रहः? वृत्त्यर्थ अवबोधकं वाक्यं विग्रहः। पूर्वं
पूर्वं वयं वृत्तिः इति दृष्टवन्तः। कृद्वृत्तिः, इदानीं पाचकः इति एकः कृद्वृत्तिः अस्ति। यदि झटिति कश्चित् शृणोति पाचकः इत्युक्ते किम् इति यदा पृच्छति, पचति इति पाचकः इति वयं विग्रहवाक्यं कुर्मः। किञ्चित् अर्थविवरणं, वृत्त्यर्थस्य अवबोधनं यद् वाक्यं करोति तद् वाक्यं विग्रहवाक्यम् इति वदामः। वृत्त्यर्थावबोधकं वाक्यं विग्रहः। वृत्तिः नाम समासादिः। समासादीनाम् अर्थं बोधयितुं यद् वाक्यं वदामः तद् वाक्यं विग्रहवाक्यं। यथा वृक्षमूलम्, वृक्षमूलम् इति कश्चन समासः अस्ति। वृक्षस्य मूलम् इति तस्य विग्रहवाक्यं। समासे एव यदा पूर्वम् उक्तवान्, न केवलं समासे विग्रहवाक्यं भवति, अपि तु अन्यासु वृत्तिषु अपि सर्वत्र विग्रहवाक्यानि भवन्ति। समासार्थ अवबोधकं वाक्यं विग्रहवाक्यम् इति मात्रम् इति वयम् अत्र स्वीकर्तुं शक्नुमः। अतएव पूर्वम् एकवाक्ये उक्तं, विग्रहवाक्य अवयव पदार्थेभ्यः परः योऽयं विशिष्ट एकार्थः तत्प्रतिपादिका भवति वृत्तिः इति पूर्व स्लाइड् मध्ये अस्माभिः दृष्टं। विग्रहवाक्य अवयव अर्थाः इत्युक्ते वृत्तौ विद्यमानानां सर्वेषामपि पदानां कश्चन अर्थः भवत्येव। वृत्तिः किं करोति इत्युक्ते तद्भिन्नं कञ्चिदर्थं बोधयति। तदर्थमेव वृत्तिः अस्ति। वृत्तेः कार्यं तदेव। विशिष्टः एकार्थः, विशिष्टः एकार्थः भवति। अतएव वयं वृत्तिं कुर्मः। अतः वृत्तिषु अन्यतमः समासः। समासो नाम कः इति अस्माभिः द्रष्टव्यं। तद् वयम् अग्रे पश्यन्तः गच्छामः। को नाम समासः? अग्रे समासः कः? समसनं समासः सर्वे जानीमः। अनेकस्य पदस्य एकपदी भवनं समासः। यत्र अनेकं पदम् अस्ति। अनेकम् इत्युक्ते किं? न एकम् अनेकम्। अनेकम् इत्युक्ते बहु इति अर्थः मात्रं न, एकतः अधिकम् इत्यर्थः। द्वयोः पदयोः बहूनां पदानां वा एकपदी भवनम्। ये शब्दाः एकत्र आगत्य ऐकपद्यं प्राप्नुवन्ति तत्र समासः अस्ति इति अर्थः। उदाहरणं प्रसिद्धं, सर्वे जानीमः। सीतायाः पतिः, सीतापतिः। अत्र सीतायाः पतिः इति विग्रहवाक्यं। समासस्य अर्थः येन वाक्येन अवगम्यते तद् विग्रहवाक्यम् इति वयं दृष्टवन्तः। सीतापतिः इति समासः, समस्तं पदं, तत्पुरुषसमासः अस्ति तत्र। अत्र कश्चन विषयः अवधातव्यः, यत् यत्किमपि शब्दद्वयं स्वीकृत्य वयं योजयित्वा समासं कर्तुं न शक्नुमः इति। तर्हि अस्माकं मनसि एकः विषयः सम्यक् ज्ञातव्यः। सुबन्तानामेव समासः भवति। सुबन्तम् इत्युक्ते किं? सुप् अन्तं सुबन्तं नाम पदानि इति स्वीकुर्मः। किन्तु एतत् पदं किमर्थम् अहं वदामि इत्युक्ते एतादृश कानिचित् टेक्निकल् पदानि पुनः पुनः उपयोगे भवन्ति। सुबन्तं, तिङन्तम् इत्येते शब्दाः अस्माकं सुबन्तम् इस् इक्वल् टु नामपदम् इति स्वीकरोतु। सुबन्ताः सर्वे सर्वाणि नामपदानि एव सुबन्ताः। सुप् इति 21 विभक्तिप्रत्ययाः सन्ति। सु औ जस् अम् औ क्षस् इति 21 विभक्तिप्रत्ययाः सन्ति। तत्र आरम्भ अक्षरं सु, नी ओ सुप् इति अन्तिमम् अक्षरं प, अनयोः योजनं कृत्वा सुप् सुप् इति वदति चेत् एते 21 विभक्तिप्रत्ययाः। केवलं 21 विभक्तिप्रत्ययाः न, तदन्ताः शब्दाः। सुबन्तं नाम नामपदम् इति। समासः सर्वदा नामपदानामेव समासः भवति इति अयम् अंशः अस्माभिः ज्ञातव्यः, न तु तिङन्तानाम्।
अथवा एकं सुबन्तं एकं तिङन्तं समासं न प्राप्नोति अथवा तिङन्त तिङ् नाम एवमेव तिप्तस्जि सिप्तस्थ मिब्वस्मस् त आथां च ठा साधां द्वम् इड्वहि महिङ् अत्र ङ इति अस्ति तीतः आरभ्य ङ पर्यन्तं क्रियापदानां तिङ् इति वयं वदामः दशसु लकारेषु अतः सरलतया वक्तव्यं चेत् सुबन्तशब्दाः नामशब्दाः तिङन्तशब्दाः क्रियाशब्दाः तिङन्तपदानि क्रियापदानि अतः शास्त्रकारः किं वदति सुबन्तयोरेव समासः भवति नामपदयोरेव समासः इतः परं सुबन्तम् इति वदामि चेत् अस्माभिः अवगन्तव्यं नामपदम् इति अर्थः सुबन्तानामेव न तु एकस्य सुबन्तस्य एकस्य तिङन्तस्य अथवा द्वयोः तिङन्तयोः समासः भवति तर्हि अस्माकं मनसि एतस्य प्रमाणं किम् इत्युक्ते पाणिनिः एव अस्माकं सर्वेषां प्रमाणं सः सूत्रं दर्शयति सः सुपा इति एकं सूत्रमस्ति सुबन्तं सुबन्तेन सह समस्यते इति बहु सरलम् अस्ति सूत्रं महत् इति न चिन्तयामः बहु सरलमेव सुबन्तं समर्थेन सुबन्तेन सह समासं प्राप्नोति अतः सुबन्तं सुबन्तेन सह समस्यते इति सूत्रकारवचनं तदेव अस्माकं कृते प्रमाणं तर्हि अस्माकं मनसि अग्रिमः कश्चन प्रश्नः भवति तर्हि कथं कुम्भं करोति इति कुम्भकारः इति समासः भवति इति कुम्भम् इति सुबन्तं करोति इति तिङन्तं खलु एवं चेत् कथम् अत्र समासः साध्यः कथं समासः जातः इत्युक्ते अत्र अस्माभिः एवं समाधानं वक्तव्यं कुम्भ इति शब्दः करोति इति तिङन्तेन सह समासं न प्राप्नोति कार इति कृदन्तेन सह एव समासं प्राप्नोति अत्र कार शब्दः एव अस्ति यद्यपि विग्रहवाक्ये करोति इति क्रियापदं तथापि समासः यदा भवति कार इति कृदन्तशब्दरूपेण तस्य परिवर्तनं भवति न तु करोति इति तिङन्तेन सह यतः कृदन्ताः सर्वे सुबन्ताः एव सर्वे कृदन्तशब्दाः सुबन्ताः एव अतः तयोः सुबन्तयोः समासः अनुमतः एव अस्ति इदानीं अहं मध्ये एवं वदामि तत्र मध्ये यदि कश्चन संशयः अस्ति किमपि अस्ति चेत् प्रष्टुं शक्यते मध्ये कोऽपि संशयः इत्यादि अस्ति चेत् प्रष्टुं शक्यते अतः सामान्यः नियमः कः इत्युक्ते सुबन्तानामेव समासः भवति अत्र केचन अपवादाः सन्ति यतः पाणिनेः एव नियमः सर्वे नियमाः सापवादाः सर्वेषां नियमानाम् अपवादाः सन्ति एव वैयाकरणानामेव सः सिद्धान्तः अस्ति यतः एकम् उदाहरणम् अग्रे वयं द्रक्ष्यामः तत् खादत मोदता इति एकं समासरूपमस्ति कदाचित् वयम् एतं प्रयोगं न श्रुतवन्तः अपि स्याम खादत मोदता इति अत्र खादत इति एकं तिङन्तं मोदत इति अन्यदेकं तिङन्तम् अनयोः द्वयोः तिङन्तयोः समासः जातः अस्ति खादत मोदत इति यस्यां क्रियायाम् उच्यते सा क्रिया खादत मोदता इति अस्ति अतः एतादृश बहु विरलतया 1% नास्ति एतादृश तिङन्तयोः समासः इति विषयः एवमेव अन्ये एकमस्ति येहि यवं येहि इति तिङन्तं यवम् इति सुबन्तम् अनयोः समासः इति अत्यन्तं विरलतया बहु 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 परिगणिताः एव तादृशाः समासाः सन्ति सुबन्तानामेव समासः इति अस्माभिः सम्यक् मनसि करणीयम् अग्रिमविषयः विग्रहवाक्यविषये वयं श्रुतवन्तः एतदपि वयं जानीमः केवलम् अहं स्मारयन् गच्छामि विग्रहवाक्यं द्विविधं विग्रहवाक्यं लौकिकं विग्रहवाक्यं अलौकिकं विग्रहवाक्यं लौकिकं विग्रहवाक्यं नाम लोके अस्माभिः प्रयुज्यमानं विग्रहवाक्यम् इदानीं सीतापतिः इति समासः तस्य विग्रहं वाक्यं द्विविधं भवति एकं लौकिकं कथं सीतायाः पतिः इति लोके प्रयोगः अस्ति
अलौकिकं विग्रहवाक्यं भवति किञ्चित् शास्त्रीयं भवति व्याकरणशास्त्रे एव अस्य उपयोगः न तु अन्यत्र अलौकिकविग्रहवाक्यं व्याकरणशास्त्रे प्रक्रियासमये एव उपयुज्यते प्रक्रियासमये वयं लौकिकविग्रहवाक्यस्य प्रयोगं न कुर्मः अलौकिकविग्रहवाक्यस्यैव प्रयोगः क्रियते अतः तद्विषये किञ्चित् ज्ञातव्यं यतः प्रक्रियासमये वयं तादृशानि पदानि पश्यामः सीतायाः इति षष्ठीविभक्तिः षष्ठीविभक्तेः प्रत्ययः अस्ति ङस् इति सीता ङस् पतिः इति प्रथमा विभक्तिः पति सु एवं भवति अलौकिकविग्रहवाक्यं सीतापतिः इत्यस्य अलौकिकविग्रहवाक्यं वदतु इत्युक्ते सीता ङस् पतिसु इति वक्तव्यम् एतदस्ति अलौकिकं विग्रहवाक्यं किन्तु वयं सामान्यतया अवगमनार्थं लौकिकविग्रहवाक्यस्य उपयोगं कर्तुं शक्नुमः एवमेव कुम्भकारः कुम्भस्य कारः कुम्भ ङस् कार सु इति विग्रहवाक्यं भवति अस्तु समासः कथं कर्तव्यः कथं समासः करणीयः इत्युक्ते युगपत् द्वयोर्द्वयोर् सुबन्तयोः समासः समासस्य एतत् वैशिष्ट्यम् अस्ति किमर्थं समासं वयं पठामः इत्युक्ते बाणभट्टस्य कादम्बरीं वयं स्वीकुर्मः चेत् पुटद्वयं पुटत्रयं यावत् एकं पदं भवति कथं तत् साध्यं समासम् उपयुज्य बाणभट्टः वा भवतु दण्डी वा भवतु दीर्घदीर्घवाक्यं कुर्वन्ति समासम् उपयुज्य दीर्घदीर्घवाक्यस्य रचनां कुर्वन्ति एकमेव पदं तत् संस्कृतस्य वैशिष्ट्येषु एतदेकं वैशिष्ट्यम् इति वक्तुं शक्नुमः समासं कृत्वा कृत्वा दीर्घं पदं निर्मातुं शक्नुमः येन महान् अर्थः अपि भवति किन्तु तत्रापि समासः द्वयोर्द्वयोः पदयोरेव भवति समासः एकस्मिन् समये शब्दद्वयमेव स्वीकर्तुं शक्नोति इदानीं तस्मिन् समासे 10 पदानि सन्ति चेदपि क्रमशः एव समासः भवति प्रथमं पदद्वयस्य योजनं तत् एकपदं भवति तदनन्तरं तृतीयपदेन सह यदा योजनं भवति तदपि एकपदं भवति एवमेव गच्छति उदाहरणार्थम् अत्र राजपुरुषागमनम् इति अस्ति अत्र 3 पदानि सन्ति राजपुरुष आगमनम् आदौ किं करणीयं राज्ञः पुरुषः राजपुरुषः इति समासः कर्तव्यः राजपुरुषस्य आगमनं राजपुरुषागमनं साक्षात् झटिति राजपुरुषस्य आगमनम् इति न भवितुमर्हति एवमेव क्रमेण अस्माभिः समासः कर्तव्यः परन्तु द्वन्द्वसमासे अस्य अपवादः द्वन्द्वसमासविषये वयं पठामः केवलम् उल्लेखं करोमि द्वन्द्वसमासे युगपत् बहूनां पदानां समासः भवति रामश्च लक्ष्मणश्च भरतश्च शत्रुघ्नश्च राम लक्ष्मण भरत शत्रुघ्नाः इति समासः भवति किन्तु अन्येषु समासेषु प्रायेण द्वयोर्द्वयोरेव योजनं भवति सर्वदा वयं समासपुस्तके वा यत्र कुत्रापि एकं पदं पश्यामः प्रायः एतत् पदं विना न चलति समासः प्रायशः प्रायेण औत्सर्गिकतया साधारणतया इत्येव वक्तव्यं यथा इदमित्थम् इति निर्धारणं कर्तुं किञ्चित् कठिनमेव भवति अतः प्रायेण इति सर्वत्र वयं शब्दं पठितुं द्रष्टुं शक्नुमः अस्तु अग्रिमः समासः भवति इति वयं श्रुतवन्तः कयोः समासः भवति इत्युक्ते एकं पदं वदति समर्थयोरेव समासः भवति समर्थः कः सामर्थ्यं नाम किम् सामर्थ्यं नाम यत्र अनयोः द्वयोः शब्दयोः यत्र परस्परम् अन्वयः भवति परस्पर अन्वितयोः सुबन्तयोरेव समासः ययोः द्वयोः सुबन्तयोः समासं वयम् इच्छामः तयोः परस्परम्
अन्वयः भवति चेदेव वयं समासं कुर्मः। कः अर्थः? इदानीं राजपुत्रः इति समासः, राज्ञः पुत्रः। अत्र राज्ञः पुत्रस्य च परस्परम् अन्वयः सम्बन्धः अस्ति। राजसम्बन्धी पुत्रः इति तत्र सम्बन्धः अस्ति। परन्तु तयोरेव राज्ञः पुत्रः इति शब्दयोः यदा परस्परम् अन्वयः न भवति तदा तयोः समासः न शक्यः। उदाहरणम् अधः दत्तमस्ति, भवति दर्शनं राज्ञः पुत्रः चोरस्य धावति इति एकं वाक्यम्। अत्र वयं जानीमः यत् संस्कृते वाक्यानि क्रमेण एव भवेयुः इति निर्बन्धः नास्ति। इतस्ततः वाक्यानि भवितुम् अर्हन्ति। वयम् आकाङ्क्षाद्वारा वाक्यस्य अर्थं ग्रहीतुं शक्नुमः। राज्ञः पुत्रः इति यद्यपि एतत् पदद्वयं समीपे एव अस्ति तथापि समासं कर्तुं न शक्नुमः परस्पर अन्वय अभावात्। राज्ञः अन्वयः कुत्र भवति? दर्शने अन्वयः भवति। राज्ञः दर्शनं तत्रैव सम्बन्धः। पुत्रः इति शब्दः कुत्र अन्वयं प्राप्नोति? चोरस्य पुत्रः। चोरेण सह एव पुत्रशब्दस्य अन्वयः, दर्शनशब्देन सह राज्ञः इति शब्दस्य अन्वयः। अनयोः राज्ञः पुत्रः इति अनयोः अत्र अस्मिन् वाक्ये परस्पर अन्वयः नास्ति इत्यतः भवति दर्शनं राजपुत्रः चोरस्य धावति इति समासं कर्तुं न शक्यते। अत्र राज्ञः पुत्रः राजपुत्रः इति समासः न भवितुम् अर्हति। कुत्र समासः भवति? यत्र द्वयोः अन्वयः भवेत्, परस्परं सम्बन्धः भवेत्, तत्रैव समासः इति एकः अत्यन्तं प्रमुखः विषयः अस्ति। अतः एतदस्ति सामर्थ्यं। सामर्थ्यं नाम एतदेव, परस्पर अन्वय शक्तिः सामर्थ्यं। परस्परम् अन्वयं कर्तुं शक्तिः अस्ति चेदेव तत् सामर्थ्यं भवति। अस्तु, अग्रिमविषयः। समासे वयं जानीमः पदद्वयमेव भवति इति। पूर्वपदम् उत्तरपदम् इति सामान्यतया उपयुज्यते। पूर्वत्र श्रूयमाणं पदं पूर्वपदम्, उत्तरत्र श्रूयमाणं पदम् उत्तरपदम्। एतद् अस्माभिः स्मरणीयम्। चोरभयम् इति समासः। चोरात् भयं चोरभयम् इत्यत्र चोरभयम् इत्यत्र चोरपदं पूर्वपदं, भयम् इति पदम् उत्तरपदम्। परन्तु विग्रहवाक्ये कथञ्चिदपि भवितुम् अर्हति। चोरात् भयम् इत्येव न, भयं चोरात् इत्यपि भवितुम् अर्हति। तत्र यत्किमपि भवतु चिन्ता नास्ति, विग्रहवाक्यं कथञ्चिदपि भवतु। परन्तु समासे चोरशब्दः एव पूर्वपदं भवति इति नियमः अस्ति। एतदर्थमेव अहम् आदौ उक्तवान्, एतदर्थमेव समासविधायकशास्त्रम् अस्माभिः ज्ञातव्यम् इति अस्ति। समासे एतत् पदमेव पूर्वं भवेत् इति नियमः अपि अस्ति। किं पूर्वपदं भवेत् इति निर्धारणं कर्तुं नियमाः सन्ति। भयचोर इति अथवा अन्यत् किमपि न भवति। एषः साधारणनियमः। इदानीं हरिश्च हरश्च कुत्रचित् तत्रापि अपवादः, अहं यथा पूर्वम् उक्तवान् अपवादाः तत्रापि सन्ति। हरिश्च हरश्च हरिहरौ इति भवति। हरश्च हरिश्च इति वदामः चेदपि हरिहरौ इत्येव रूपं, परन्तु कुत्रचित् भिन्नमपि भवति। कुक्कुटश्च मयूरी च कुक्कुटमयूर्यौ। एवमेव मयूरी च कुक्कुटश्च मयूरकुक्कुटौ इत्यपि कुत्रचित् प्रायेण इत्येव, अतः अस्माभिः सर्वदा स्वीकरणीयं भवति। एतदेव अस्ति पूर्वपद उत्तरपद विषयः। किं पदं पूर्वपदं, किं पदम् उत्तरपदम् इति नियमः समासे अस्ति। अस्तु, अग्रे समासप्रक्रिया कथं भवति?
कथं समासप्रक्रिया भवति? काचित् तत्र रीतिः अस्ति, सा नाम प्रक्रिया इति उच्यते। सुबन्तानामेव समासः इति अस्माभिः पूर्वम् उक्तं। समासं यदा वयं कुर्मः तदा किं भवति? पूर्वपदे उत्तरपदे च विद्यमाना सुविभक्तिः लुप्यते। सुबन्तं नाम किं? प्रातिपदिकं भवति। सुप्रत्ययः अन्ते भवति। पूर्वमहम् उक्तवान् तदेव सुबन्तम्। इदानीम् उदाहरणं सीतायाः पतिः। सीतायाः इति षष्ठी एकवचनमस्ति, पतिः इति प्रथमैकवचनं। सीता इति शुद्धरूपस्य नाम प्रातिपदिकम्। एतत् वयं जानीमः इति अहं चिन्तयामि। प्रातिपदिकम् इति नामपदस्य शुद्धं रूपं, मूलं रूपं यदस्ति तस्य नाम प्रातिपदिकम्। सीता इति प्रातिपदिकात् परं ङस् इति कश्चन विभक्तिप्रत्ययः अस्ति। पति इति प्रातिपदिकात् परं सु इति कश्चन विभक्तिप्रत्ययः अस्ति। समासं यदा कर्तुं वयं प्रवृत्ताः का प्रक्रिया भवति इत्युक्ते एतद् उभयमपि कर्तितं भवति। ङस् अपि गच्छति, सु अपि गच्छति। तर्हि कथं तिष्ठति? सीता पति इति प्रातिपदिके शिष्येते। तर्हि सीतापति इति नूतनमेकं प्रातिपदिकं जातं। पश्यतु, सीता इति गतम्, इदानीं पति इत्यपि गतम्। अनयोः योजनं कृत्वा इदानीं नूतनं प्रातिपदिकं जातं सीतापति। इतः परं पूर्वतनं सर्वं गतं, नूतनं पदम् अभवत्। इतः परम् इकारान्तं प्रातिपदिकं भवति तत् हरिशब्दः इव। सीतापतिः, सीतापति, सीतापतयः, सीतापतिं, सीतापति, सीतापतीन्, एवं भवति। सर्वाणि रूपाणि सम्भवन्ति। अतः सीतापतिः इति तत्र नूतनः शब्दः, पतिशब्द इव न, सीतापतिः हरिशब्द इव भवति। किं भवति? पूर्वपदस्य उत्तरपदस्य च विभक्तिप्रत्ययः लुप्तः भवति। पुनः अन्ते नूतनम् एकं विभक्तिप्रत्ययं वयं योजयामः। एषा एव प्रक्रिया। आदौ प्रातिपदिकयोः सुब् लुप्यते, पुनः नूतनमेकं प्रातिपदिकं भवति, ततः नूतन सुबुत्पत्तिः, नूतन एक सुप्रत्ययस्य योजनं वयं कृत्वा नूतनं शब्दम् अत्र समासद्वारा आनयामः। उदाहरणं पश्यतु, रामलक्ष्मणौ। अत्र राम लक्ष्मण इति अस्ति। रामश्च लक्ष्मणश्च, राम लक्ष्मण। अत्र द्विवचनं करणीयम्। तर्हि उत्तरपदस्य विभक्तिः तथैव स्थाप्यते इति नास्ति। रामलक्ष्मणः न भवति, गच्छति, विभक्तिलोपः भवति। पुनः नूतना योग्या विभक्तिः योज्यते। एषा एव सामान्य प्रक्रिया। कस्यचित् अपि समासस्य विषये अस्माभिः करणसमये एतत् ज्ञातव्यम्। अग्रिमः विषयः, समासकरणसमये समासं यदा वयं कुर्मः तदा ज्ञातव्याः सामान्यतया 6 विषयाः 7 विषयाः सन्ति। क्रमेण एकमेकं पश्यामः। सामान्यतया सर्वम् अत्र अन्तर्भवति इति नास्ति। समासकरणे ज्ञातव्याः केचन अंशाः। आदौ यथा मया उक्तं, समासविधायकं शास्त्रम् अस्माभिः ज्ञातव्यम्। इत्युक्ते केन सूत्रेण समासः भवति इति अस्माभिः ज्ञातव्यम्। यतः समासकरणम् अस्माकम् इच्छानुसारं न भवति। वाक्ये साधुत्वं भवेत्, परन्तु समासः साधुः भवेत् इति निर्बन्धः नास्ति। एकम् उदाहरणं पश्यामः। गुरवे दक्षिणा इति एकं वाक्यं प्रसिद्धं। तादर्थ्ये चतुर्थी। गुरोः कृते या दक्षिणा दीयमाना अस्ति तादर्थ्ये चतुर्थी विभक्ति योजिता, गुरवे दक्षिणा। अत्र गुरवे दक्षिणा इति वाक्यं साधु, परन्तु गुरवे दक्षिणा इत्यर्थे गुरुदक्षिणा इति समासः असाधुः इति वदति। विधायकशास्त्रं नास्ति तत्र इत्येतदस्ति कारणम्। किमस्ति विधायकशास्त्रं?
किम् अस्ति चेदेव समासः भवति इत्युक्ते तत्र केचन नियमाः सन्ति। चतुर्थी तदर्थार्थ बलिहित सुखरक्षिते उदाहरणार्थम् एतानि पदानि सन्ति चेदेव चतुर्थ्यन्तं पदं समस्यते इति पाणिनिः उक्तवान् अस्ति। तर्हि तद् नास्ति अत्र। तर्हि किं करणीयम् इत्युक्ते अन्ते गुरोः दक्षिणा इत्येव करणीयं। गुरोः दक्षिणा गुरुदक्षिणा इत्येव गुरुदक्षिणा इति समासः। यत्र यत्र वाक्यं तत्र योजनं कृत्वा समासं कुर्मः इति चिन्तनं साधु न भवति। समासविधायकं शास्त्रं तत्र बहु मुख्यम्। अस्माभिः एकैकवारं तद् द्रष्टव्यं भवति। अन्यदेकं प्रसिद्धम् अस्ति, सर्वे वयं पठिष्यामः अपि। द्वितीया तत्पुरुषसमये द्वितीया श्रितातीत पतितगतात्यस्थ प्राप्तापन्नैः। द्वितीयान्तं पदं श्रित अतीत पतित गत अत्यस्थ प्राप्त आपन्न शब्दैः सह समासं प्राप्नोति। एतैः परिगणितैः शब्दैः, परिगणना नाम पाणिनिना उक्ताः ये शब्दाः तैः सहैव समासं प्राप्नुवन्ति इति शास्त्रं वदति, न तु तदितरपदैः सह। अतः सूत्रं किं वदति इति अस्माभिः सम्यक् ज्ञातव्यम्। अतएव ग्रामं गतः ग्रामगतः इति भवति। एषः प्रथमः विषयः। द्वितीयविषयः पूर्वपदनिर्णयः। समासे पूर्वपदम् उत्तरपदम् इति वयं दृष्टवन्तः। किं पूर्वपदं भवेत् किम् उत्तरपदं भवेत् इति नियमः अस्ति। पूर्वमेकम् उदाहरणम् अस्माभिः दृष्टं हरिहरौ इति। हरिश्च हरश्च इति विग्रहः वा भवतु, हरश्च हरिश्च इति विग्रहः वा भवतु, हरिहरौ इत्येव समासः भवति। तत्र अन्यत् किञ्चित् कारणमस्ति। तेन कारणेन हरिशब्दः एव आदौ भवति। तद् वयम् अग्रे द्रक्ष्यामः। तृतीयं, समस्तं पदं यदा भवति तस्य किं लिङ्गं करणीयम्। लिङ्गत्रयम् अस्ति इति वयं जानीमः। पुल्लिङ्गः, स्त्रीलिङ्गः, नपुंसकलिङ्गः। किं लिङ्गं भवेत् इति अस्माभिः ज्ञातव्यम्। बहूनि उदाहरणानि सन्ति, भ्रमाः अपि सन्ति। उदाहरणं पञ्चपात्रम् इति अस्ति अथवा त्रिलोकी इति अस्ति। त्रयाणां लोकानां समाहारः इति विग्रहः। त्रिशब्दः अपि पुल्लिङ्गे, लोकशब्दः अपि पुल्लिङ्गे, किन्तु समासः यदा भवति स्त्रीलिङ्गे जातं। त्रिलोकी इति जातम्। एवं बहुत्र अस्ति। किं कर्तुं शक्नुमः, कथम् एतद् निर्धारणं कर्तुं शक्नुमः, तदपि अस्माभिः द्रष्टव्यम्। एकः उपायः अस्ति, पाणिनिना उक्तः उपायः। लिङ्गं परवल् लिङ्गं द्वन्द्व तत्पुरुषयोः। द्वन्द्व समासे तत्पुरुषसमासे उत्तरपदं यदस्ति तस्य लिङ्गम् अस्माभिः स्वीकरणीयम् इति अस्ति। एवम् अन्येपि नियमाः सन्ति। अत्र तद् नास्ति, अन्यत्रापि एवं नियमाः सन्ति। अतः समासकरणे किं लिङ्गं भवेत् इति एते विषयाः अवधातव्याः विषयाः। किमपि अस्माभिः वक्तुं न शक्यते इत्येतदर्थं वदामि। अस्तु, चतुर्थविषयः पूर्वपदे विशेषाः। इदानीं पूर्वपदं किम् इति निर्धारणीयम् इति अस्माभिः उक्तम्। पूर्वपदं किम् इति इदानीं निर्णीतं भवतु, परन्तु पूर्वपदं तथैव भवति इति नियमः नास्ति। उदाहरणं दीर्घा रज्जुः इति विग्रहः। रज्जुशब्दः स्त्रीलिङ्गे, अतः तस्य विशेषणं दीर्घा इति स्त्रीलिङ्गे कृतमस्ति। दीर्घा रज्जुः इति विग्रहवाक्यं। यदा वयं समासं कुर्मः दीर्घरज्जुः इति भवति। पुंवत् भावः भवति इति व्याकरणे एकः प्रयोगः। पुंवत् भवति, पुल्लिङ्गवत् भवति। पुल्लिङ्गे यथा भवति तथा भवति। पुल्लिङ्गे दीर्घशब्दः कथं भवति, दीर्घ इत्येव भवति। अतः पुंवत् भावः भवति। एवमेव राजपुत्रः, राज्ञः पुत्रः। अत्र राजन् इति नकारान्तं प्रातिपदिकं वयं जानीमः। राजन्, राजा, राजानौ, राजानः। राजन् इति नकारान्तं प्रातिपदिकं पूर्वपदं। राजन् इत्यत्र यत् नकारान्तं तदस्ति, नकारस्य लोपः भवति। राजपुरुषः इत्येव अथवा राजपुत्रः
इति सिद्ध्यति। अतः पूर्वपदे केचन विशेषाः सम्भवन्ति इति अस्माभिः ज्ञातव्यम्। अग्रे उत्तरपदेपि केचन विशेषाः भवन्ति। उदाहरणं काशीराजः। राज इति शब्दम् अहं पूर्वपदे उक्तवान्। इदानीम् उत्तरपदे स्वीकरोति चेत् काशी इति पूर्वपदं, राजन् इति उत्तरपदं। समस्तपदं तु काशीराजा न भवति, काशीराजः इति अकारान्त पुल्लिङ्गवत् रूपं भवति। कथं महोदय? महाराजा इति एव कुल न न न, महाराजः, काशीराजः। एवं उदाहरणानि भवन्ति। एवं नवरात्र शब्दः अस्ति, बहुत्र अस्माभिः प्रयुज्यमानः शब्दः। नवरात्रं, नवानां रात्रीणां समाहारः नवरात्रं। रात्रि शब्दः किञ्चित् नवरात्रिः वा नवरात्रं वा इति संशयः भवति अस्माकम्। एकः नियमः अस्ति, एक उदाहरणं संख्यापूर्वं रात्रं क्लीबम् इति एकः नियमः अस्ति। रात्रिशब्दात् पूर्वं यदि संख्याशब्दः अस्ति तर्हि तद् क्लीबं भवति इति एकः नियमः अस्ति। एवम् अस्माभिः उत्तरपदस्य विशेषाः अपि ज्ञातव्याः। अथवा सर्वा रात्रिः, सर्वरात्रः इति पुल्लिङ्गे अस्ति, अकारान्त पुल्लिङ्गवत् जातं। तत्सर्वं वयम् अग्रे द्रक्ष्यामः। अतः पूर्वपदेपि विशेषाः भवन्ति, उत्तरपदेपि विशेषाः भवन्ति। सन्धिप्रभृतीनि कार्याणि अवश्यं करणीयानि। इदानीं बहूनि विद्यायाः आलयः, विद्या आलयः, सवर्णदीर्घसन्धिः कर्तव्यः एव। अनयोः द्वयोः अपि यत्किमपि एतादृशानि बहूनि उदाहरणानि। महेशः, महा ईशः महेशः, सूर्यस्य उदयः, सूर्योदयः। एवम् अस्माभिः अनिवार्यरूपेण सन्धिकार्यं समासे करणीयम्। एकवाक्यमेव प्रमाणं। संहिता एकपदे नित्या, नित्या धातूपसर्गयोः, नित्या समासे, समासे सन्धिः नित्यः, समासे संहिता नित्या इति नियमात् सन्धिकार्यम् अवश्यं करणीयम्। अग्रिमं समस्तपदात् विभक्त्युत्पत्तिः। समासकरणानन्तरम् अन्ते अस्माभिः योग्या विभक्तिः अन्ते योजनीया। इदानीं समस्तं पदं सिद्धं, तदनन्तरं तत्र का विभक्तिः भवेत् इति अस्माभिः योजनं कृत्वा अस्माभिः ज्ञातव्यमस्ति। अतः एतेषु विषयेषु अस्माभिः अवधानं करणीयम्। अत्र केवलं समासस्य पठनं न, एतादृशानां विशेषाणामपि पठनं भवत्येव अस्मिन् समासपठने। अतः एतेषु विषयेषु अपि अस्माभिः अवधानं कर्तव्यं भवति। अस्तु, इतोपि 5 निमेषम् अहं स्वीकरोमि, अनन्तरं सन्देहनिवारणं कृत्वा समापयामि। अग्रे विग्रहवाक्यविषये वयं दृष्टवन्तः। विग्रहवाक्यं, लौकिकं विग्रहवाक्यम्, अलौकिकं विग्रहवाक्यम् इति वयं दृष्टवन्तः। अत्र अन्ये एकः विषयः अस्ति अस्माभिः ज्ञातव्यः, स्वपदविग्रहः, अस्वपदविग्रहः इति। स्वपदविग्रहः समासस्य अर्थः विग्रहवाक्येन वर्ण्यते इति वयं जानीमः। यदा सः अर्थः समासघटकैः पदैः एव भवति, इत्युक्ते समासे विद्यमानानि पदानि एव यदा अर्थविवरणं कुर्वन्ति सः स्वपदविग्रहः। समासे विद्यमानपदानि एव उपयुज्य अथवा प्रायः सहायकशब्दैर्वा यदा विग्रहवाक्ये प्रयोगः क्रियते तर्हि सः स्वपदविग्रहः। समासघटकपदसहितं वाक्यं स्वपदविग्रहः इति स्वीकुर्मः। सीतापतिः प्रसिद्धमेव उदाहरणम् इति समासः। विग्रहवाक्यं समासघटकाभ्यां ताभ्यां सीतापति शब्दाभ्याम् एव क्रियते, सीतायाः पतिः इति। अतः सः स्वपदविग्रहः। एवमेव बहुव्रीहौ वयं प्रसिद्धतया जानीमः, पीताम्बरः, पीतम् अम्बरं यस्य सः इति पीताम्बरः। तत्रत्य पदम् उपयुज्यैव यदा विग्रहः क्रियते तस्य नाम स्वपदविग्रहः।
अग्रिममस्ति अस्वपदविग्रहः। अस्वपदविग्रहः इत्युक्ते किं? समास अघटकशब्दैः यदा भवति तदा इति अर्थः। समासस्य विग्रहः समासघटकपदानि विहाय अन्यैः पदैः यदा वर्ण्यते तदा अस्वपदविग्रहः। समासघटकपदरहितं वाक्यम् अस्वपदविग्रहवाक्यम्। समग्रतया संपूर्णतया भिन्नं भवति इति न, द्वयोः शब्दयोः एकः शब्दः समासघटकशब्दः, अन्यः तु तदितरशब्दः भवति। उदाहरणम् उपकृष्णम् इति एकः समासः, अव्ययीभावसमासः। कृष्णस्य समीपे, अत्र कृष्णस्य समीपे इति समीपार्थकः उपशब्दः अत्र विग्रहवाक्ये नास्ति। विग्रहे तु तत् उपशब्दः न श्रूयते। उप इति पदस्य अर्थं वर्णयितुं समीपे इति अर्थः शब्दः विग्रहवाक्ये प्रयुक्तः। अतः सः एकरीत्या कुम्भकारः अपि एवमेव, कुम्भं करोति इति कुम्भकारः, अत्र कारशब्दः विग्रहवाक्ये नास्ति। अतः सः अपि अस्वपदविग्रहः इति वक्तुं शक्नुमः। अस्तु, अग्रे समासभेदाः एतत् अस्माभिः ज्ञातविषयः, तत् केवलम् उल्लेखं कृत्वा अद्य अहं समापयामि। समासः द्विविधः, केवलसमासः, विशेषसमासः। योजनं करणीयम् अस्माभिः, पृथक् पृथक् कृतमस्ति मया। केवलसमासः इति न, केवलसमासः विशेषसमासः इति एकपदं भवति। यदा द्वन्द्वः, अव्ययीभावः, बहुव्रीहिः इति विशिष्टेन नामधेयेन सह समासः यदा भवति सः विशेषसमासः। केचन समासाः एवं सन्ति येषां किमपि निर्दिष्टं नाम नास्ति। यथा पूर्वं भूतः, भूतपूर्वः प्राचार्यः, भूतपूर्वः प्रधानमन्त्री एक्स् इति वदति। भूतकाले आसीत्, फार्मर् इति अर्थे इति आदि वदामः, परन्तु अस्य किमपि निर्दिष्टं नाम नास्ति। यस्मिन् समासे एवं कस्मिन्नपि प्रभेदे यत्र न अन्तर्भवति सः केवलसमासः। परन्तु केवलसमासाः बहु विरलाः, प्रायेण विशेषसमासः एव अस्ति। विशेषसमासे चत्वारः प्रभेदाः प्राधान्येन सन्ति, चत्वारः एव प्रभेदाः सन्ति। अव्ययीभावः प्रथमतया, तदेव अस्माकं सूत्रक्रमेण पश्यामः चेत् प्रथमम् अव्ययीभावः अस्ति, अनन्तरं तत्पुरुषः, तदनन्तरं बहुव्रीहिः, अनन्तरं द्वन्द्वः। प्रधानभेदाः अव्ययीभावे अर्थम् अनुसृत्य 33 भेदाः सन्ति। समासपुस्तके वयं द्रष्टुं शक्नुमः। अव्ययं, विभक्ति, समीप, समृद्धि, वृद्धि इति बहुषु अर्थेषु अव्ययीभावसमासः अस्ति। 33 अर्थेषु अव्ययीभावः अस्ति। तत्पुरुषसमासे सामान्य तत्पुरुषः, विशेष तत्पुरुषः, द्वितीयातः सप्तमी पर्यन्तं द्वितीया तत्पुरुषः, तृतीया तत्पुरुषः, एतत् सर्वं सामान्य तत्पुरुषः। कर्मधारयः अपि तत्पुरुषस्यैव प्रभेदः, द्विगुः अपि तत्पुरुषस्यैव प्रभेदः। नञ् प्रभृतयः इत्युक्ते नञ्-समासः, कुसमासः, प्रादिसमासः, गतिसमासः, उपपदसमासः इति नञ् प्रभृतीनां पञ्चविधं वर्णयन्ति। पञ्चप्रभेदाः सन्ति। एते सर्वे तत्पुरुषस्यैव प्रभेदाः। पुस्तके षोडशः समासः इत्यपि भवति, परन्तु प्राधान्येन चतुर्विधाः एव समासाः। अन्यत् सर्वम् अत्रैव अन्तर्भवति। द्विगुः अपि तत्पुरुषे एव अन्तर्भवति, कर्मधारयः अपि तत्पुरुषे एव अन्तर्भवति। एवमेव बहुव्रीहिः, सामान्य बहुव्रीहिः, विशेष बहुव्रीहिः, द्वन्द्वसमासः अपि एवमेव। इतरेतरद्वन्द्वः, समाहारद्वन्द्वः वयं जानीमः सामान्यतया। रामश्च लक्ष्मणश्च रामलक्ष्मणौ इतरेतरद्वन्द्वः। समाहारद्वन्द्वे पाणी च पादौ च येषां समाहारः पाणिपादम् इति द्वन्द्वस्य द्वैविध्यम्। अतः समासः द्विविधः, केवलसमासः,
विशेषसमासः। विशेषसमासः चतुर्विधः, चातुर्विध्यं वयं दृष्टवन्तः। अग्रे वयम् एतस्य विस्तरेण एकमेकं पठामः। इतोपि समाससम्बन्धे केचन विषयाः अपि सन्ति, तेपि वक्तव्याः। तदनन्तरं समासे किञ्चित् वयं विशेषतया प्रवेशं कुर्मः। अग्रिमे वर्गे वयं मिलामः। अत्र इदानीं 5 निमेषम् अस्माकं मनसि केऽपि सन्देहाः सन्ति चेत् प्रष्टुं शक्नुमः। यदि कस्यचित् सन्देहः अस्ति तत्र हैंड रेस इति यत् दत्तम् अस्ति तद् कर्तुं शक्नुमः। कृत्वा वयं प्रश्नं प्रष्टुं शक्नुमः। तत्र अस्माकं अधः एव गोपिका भगिनी भवती प्रष्टुं शक्नोति। अनम्यूट कृत्वा कृपया पृच्छतु गोपिका भगिनी। जम्बूनाथन महोदयः अपि प्रष्टुं शक्नोति। अनम्यूट कृत्वा कृपया पृच्छामः। नमस्ते महोदय। अग्रिमवर्ग कदा भवति भविष्यति? वयं सूचनाः अन्तिमे दद्मः महोदय। ओके, धन्यवादः। ललिता भगिनी भवती प्रष्टुं शक्नोति। नमस्ते महोदय। वदतु भगिनी। गोपिका भगिनी वदति वा अहं पृच्छामि वा? आं, ललिता भगिनी पृच्छतु। धन्यवादः। नमस्ते महोदय। समासः इति सब्जेक्ट् एव किञ्चित् कठिनमेव अस्ति। सम्भाषणसमये समस्तपदं प्रयुज्य सम्भाषणं कर्तुम् उचितं वा, अथवा सम्भाषणसमये अस्माकं स्तरे सम्भाषणं कर्तुं समये समस्तपदं प्रयुज्य सम्भाषणं करणीयम् इत्युक्ते बहु कठिनम् अस्ति खलु? इदानीं स्वाभाविकतया यत्र कुत्रचित् समासः यत्र अस्ति तत् स्वाभाविकतया वयं कुर्मः चेत् दोषः नास्ति। इदानीं बहु प्रयत्नेन समासः कर्तव्यः एव इति नियमः नास्ति। यतः अग्रे वक्ष्यामि। कारणम् एतत् सम्पूर्णसमासः आप्षनल् एव। संपूर्ण महाविभाषा इति हेड् मध्ये एव एतत् अन्तर्भवति। तत्र यानि सूत्राणि उक्तानि सर्वमपि आप्षनल् एव। भवती समासं कर्तुमपि शक्नोति, समासं विना वाक्ये वक्तुमपि शक्नोति। समासः कर्तव्यः एव इति नियमः नास्ति। परन्तु समासकरणसमये किं किम् अवधातव्यम् इति एतदर्थमेव एते नियमाः। समासः करणीयः एव इति नियमः, निर्बन्धः सम्भाषणसमये नास्ति। कुत्र निर्बन्धरूपेण करणीयम् इत्येतदर्थमेव अहम् उक्तवान्। यदा वयं समासं द्वयोः शब्दयोः कुर्मः तत्र सन्धिकार्यमेव अनिवार्यं, किन्तु समासकार्यं सर्वदा करणीयम् इति निर्बन्धः नास्ति। यदि इच्छति करोतु, जनानाम् अवगमनमेव मुख्यं। तदर्थम् इदानीम् उदाहरणं पश्यतु। अहं विद्यालयं गच्छामि इति तद् कथनमेव कठिनं। तत्र विद्यालयं गच्छामि इति कथनम् अत्यन्तं ललितं भवति, सरलं भवति। अतः यत्र सारल्यम् अस्ति तत्र अवश्यं समासं कुर्मः। अस्तु महोदय, धन्यवादः। नमस्कारः महोदय। मम एकः संशयः अस्ति। प्रथमा षष्ठी तत्पुरुषयोः मध्ये भ्रमः भवति। इदानीं विग्रहवाक्यं पश्यामः चेत् पूर्वं कायस्य इति तत्रापि षष्ठी विभक्तिः भवति। षष्ठी तत्पुरुषसमासे अपि सर्वत्र षष्ठी विभक्तिः भवति। तत् कथं वयं विस्तरेण पठामः भगिनी। यदा तत्पुरुष पठनसमये तस्य एतदस्ति वयं कुर्मः, तदानीं कश्चन भेदः अस्ति, तदा वयं तत् पश्यामः। अस्तु महोदय, धन्यवादः।
श्रीनिवासन महोदय भवान् प्रष्टुं शक्नोति। कृपया अनम्यूट कृत्वा पृच्छन्तु। कृष्णन् महोदयः अपि प्रष्टुं शक्नोति, राधा भगिनी अपि प्रष्टुं शक्नोति। धन्यवादः। समासपदस्य लिङ्गस्य निर्णयं कथं भवति? कोऽपि विधिः अस्ति वा? आम् आम्, विधिः अस्ति। परवल् लिङ्गं द्वन्द्वतः अहम् उक्तवान् किल, लिङ्गं परवत् भवति, परत्र यत् लिङ्गम् अस्ति तद् भवति इति अस्ति। तस्य विषये वयम् अध्ययनं करिष्यामः अग्रे। धन्यवादः महोदय। नमस्ते महोदय। आम्, केवलसमासः इत्युक्ते विवरणं किञ्चित्। केवलसमासः नाम कस्मिन्नपि प्रभेदे सः न अन्तर्भवति। तत् केवलं बहु विरलतया विद्यमान इति कारणेन तत् केवलसमासः इति एकं नाम दत्तम्। अत एव एतद् उदाहरणं मया उक्तम्। अन्यत् सर्वमपि एतेषु प्रभेदेषु कुत्रापि अन्तर्भवति। केवलसमासः अत्यन्तं विरलतया विद्यमानः। एवमेव बहुव्रीहौ अपि किञ्चित् अस्ति, तद् अहम् अग्रे वदामि। तादृश केवलसमासः अत्यन्तं विरलः एव। अस्तु महोदय, धन्यवादः। यदा वसुन्धरा भगिनी अपि प्रष्टुं शक्नोति। नमस्कारः महोदय। समासविधायकं शास्त्रं तत् पुनः वक्तुं शक्यते वा? समासविधायकं शास्त्रं नाम समासनिमित्तं समासनिर्धारणार्थं यत् सूत्रं पाणिनिः वदति तदेव समासविधायकं शास्त्रं नाम। प्रत्येकमपि समासस्य एवं विधायकशास्त्रमस्ति, तदनुसारमेव तत्र समासनिर्माणं कर्तुं वयं शक्नुमः। तदेव समासविधायकं समासस्य विधानाय विद्यमानं शास्त्रं समासविधायकशास्त्रम्। सप्त विभक्ति विषये अपि एतदेव वा शास्त्रं? तत्पुरुषसमास सम्पूर्णं सर्वेषां निमित्तं तदेव। अस्तु महोदय, धन्यवादः। धन्यवादः। मीनाक्षी भगिनी प्रष्टुं शक्नोति। नमस्ते। आं महोदय। भवान् ये स्लैड्स् शेर् करोति वा? शक्यते शक्यते, आमां। धन्यवादः। अन्यस्य कस्यचित् सन्देहः अस्ति चेत् अन्म्यूट् एव अस्ति, प्रष्टुं शक्नुमः। उमा भगिनी अपि प्रष्टुं शक्नोति। उमा भगिन्याः तत्र न श्रूयते सम्यक्। तत्र भगिनी प्रष्टुं शक्नोति। हरि ओम् महोदय। अत्र मम तथैव किं संशयः अस्ति चेत् तत्र रात्रं नवरात्रं तत्र भवान् उक्तवान् किल, तत्र नवरात्रम् एव समीचीनम् इति। नवरात्रिः न आगच्छति किल, तत्र रात्रं सर्वदा संख्या पूर्व संख्या आगच्छति चेत् निश्चयेन रात्रमेव आगच्छति किल। तदेव रात्रि शब्दात् पूर्वं
संख्याशब्दः अस्ति चेत् तत्र नपुंसकलिङ्गं भवति इत्येव तद् वदति तद् वाक्यं संख्यापूर्वं रात्रं क्लीबम् इति वदति यदि रात्रिशब्दात् पूर्वं संख्याशब्दः अस्ति तर्हि नपुंसकलिङ्गे भवति पञ्चरात्रं नवरात्रं पञ्चरात्रशब्दः बहु प्रसिद्धः अस्ति पाञ्चरात्रागमः इति सर्वम् अस्ति पञ्चरात्रं नवरात्रं यदि रात्रिशब्दः संख्यापूर्वकः तर्हि नपुंसकलिङ्गं समानमेव न अन्यत्र भिन्नभिन्नं भवति इदानीम् अतएव अहम् उक्तवान् सर्वा रात्रिः सर्वरात्रः पुल्लिङ्गे भवति तद् भिन्नं संख्या मात्रं पूर्वम् अस्ति चेत् नपुंसकलिङ्गम् इति वयं नियमं पश्यामः अग्रे एतत् सर्वं विस्तरेण द्रक्ष्यामः अस्तु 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 महोदय नमस्ते महोदय नमस्ते उमा अस्मि इदानीं समासपाठने वर्गे तु सूत्रसहितं पाठनीयं वा अथवा किमर्थं चेत् किञ्चित् कष्टं किल तेषां कृते सूत्रं सर्वं वदामः अस्माभिः एतत् सर्वम् अस्माकं कृते एव इदानीं छात्राणां कृते एतद् आरम्भे सूत्रसहितं पाठनं न कुर्मः यथा अस्माकं क्रमः अस्ति तथैव गच्छतु एतद् अस्माकं ज्ञानाय किञ्चित् यावद् अपेक्षितं तावत् वयं पठामः तदा लाभाय भवेत् इति मनसि कृत्वा एव एतादृशं कृतमस्ति एतत् सर्वछात्राणां कृते आदौ कष्टाय भवति आं महोदय धन्यवादः एतत् सर्वेषां कृते नास्ति अस्माकं कृते एव अस्तु भगिनी तदा अन्यथा प्रश्नाः न सन्ति आम् आम् अद्य वर्गः सम्यक् अभवत् धन्यवादः महोदय सर्वेभ्यः धन्यवादः सूचनाः सन्ति महोदयः यत् पुस्तकम् उक्तवान् वर्गसमये समासपुस्तकम् इति अस्माकं संस्कृतसेवा इति वेब्सैट् मध्ये अपि लभते संस्कृतसेवा.com शॉप इति गत्वा तत्र वयं समासपुस्तकानां क्रयणं कर्तुं शक्नुमः अग्रे अयं वर्गः प्रति गुरुवासरं भवति अतः अग्रिमवर्गः अग्रिमे गुरुवासरे भविष्यति सप्ताहे वर्गद्वयम् अपि भवितुमर्हति अतः वयम् अग्रिमं गुरुवासरे निश्चयेन मिलामः शुक्रवासरे अपि वर्गः भविष्यति एवं वयं समासपाठं पठामः अद्य वयं शान्तिमन्त्रम् उक्त्वा समापयामः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ओम शांति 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 धन्यवादः अग्रिम गुरुवासरे मिलामः।